नारायणः या पृथिव्यौ च नारायणः कालश्च नारायणः दिशश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदं सर्वं यद्दूरै यद्भव्यो निष्कलो तमसः परस्तात् तमेवं विद्वान् भवति नान्यः पन्था विद्यते जनाय। प्रजापतिश्चर्दिगर्भे अन्तः अजायमानो बहुधा विजायते। तस्यानिरासन्वयोनिम् श्रीशे लक्ष्मीर्च पत्न्यो यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः। नमो ऋताय ब्राह्मये त्रिसन्धानं जनयन्तः तैवाग्रे ददब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य दीर्घासन्वसे श्रीसदे लक्ष्मीर्द्यपत्न्यो अहोरात्रे भाष्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मणिसाना अमुं मणिसाना सर्वं मणिनाते तस्माज्जाता जावयः यत्पुरुषं यदतुः सविता व्यकल्पयन् उगन्तिमस्य तौ बाहो काहोरोपाता उच्येते। ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः पूरोदतस्य यद्वैश्चः पत्यागुं शूद्राजायत। चन्द्रमा मनसो जातः चक्षो सूर्यो जायत। उगादिन्द्रस्थाग्निश्च प्राणात् वायुरजायत। नाभ्यासीदन्तरिक्ष तीर्ष्णो द्यौः समवर्तत। पत्यां निर्दिशः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं पद विश्वदः परमान् नित्यं विश्वनारायणगं हरे। विश्वमेवेदं पुरुषः तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतं शिवमच्युत नारायणमहात्मेयं विश्वात्मानं परायण नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वन्नारायणः परः नारायणपरा ध्याता ध्यानं नारायणः परः। यत्र किञ्चित् सर्वं दृश्यते श्रूयते पिबा अन्तर्भगित्तदर्थर्वव्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेतं विश्वशम्भुवात् पद्मघोषप्रतीकाशकुं हृदयं च इतो मुहात् अतो नित्याविदस्यान्तेनापजहार चक्रप्रविद्वान् प्रजितस्तदस्रः तमेवं विद्वानमृतैव भवति अन्यपन्थायनाय विद्यते। यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् एकघाटमानसदत्ते यत्र पूर्वे साध्या सन्ति देवमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् भवति नान्यः पन्था विद्यते जनाय। प्रजापतिश्च हृदिगर्भे अन्तः अजायमानो बहुधा विजायते। तस्याविरासन्वयोनिम् श्रीशते लक्ष्मीः अश्विनौ व्यात्तम् इष्टं मणिषाणा अमुं मणिषाणा सर्वं मणिषाणा दधायत तस्मादश्वाजायन्त।